अद्य 25-2000 वर्षस्य अक्टोबर् मासस्य 13 दिनाङ्कः। इदानीम् इटली इति राष्ट्रे अस्मि अहं। पियोवे दि साको इति स्थाने अस्मि अहम्। अत्र एव अहं ह्यः एव आगतवान्, दिनद्वयम् अत्र भविष्यामि। इतः पाद्वा इति नगरस्थानमस्ति, लघुनगरं पट्टणम् इति अहं वक्तुं शक्नोमि। ह्यः एव अहं वेनीसिया, तत्र लिखितं वेनीसिया इत्युक्ते वेनिस्, इटली मध्ये नगरमस्ति वेनीसिया। तत्रैव अहं ह्यः मुम्बैतः म्यूनिक् जर्मनी पर्यन्तम् अहं विमानयानेन आगतवान्। ततः म्यूनिक्तः वेनिस् पर्यन्तं द्वितीयविमानयाने आगतवान्। इत्युक्ते तत्र एकहोरायाः दूरमेव, एकहोरा विमानयानेन म्यूनिक् तः वेनीसिया पर्यन्तं। तदनन्तरं 40 निमेषस्य दूरमेव वेनीसियातः अत्र पियोवो दे साको इति स्थानं प्रति आगतवान्। अत्र कार्यालयस्य कार्यम् अस्ति, अतः एव आगतवान्। कार्यालयं तु इतः केवलं 7-8 किलोमीटर् दूरे एव तोन्याना इति स्थाने अस्ति। तोन्याना एव वर्टिविकम् इति मम कार्यालयस्य तत्र फ़्याक्ट्री अस्ति। तत्र गतवान् अद्य किञ्चित् समयस्य कृते। श्वः परश्वः तत्र किं वदामि, तत्र मीटिङ्ग् भविष्यति। अत्र पायिण्ट्स् होटेल् इति स्थानमस्ति। पायिण्ट्स् होटेल् इतः एतदेव पायिण्ट्स् होटेल् अहम् इदानीं दर्शयिष्यामि। पायिण्ट्स् होटेल् मध्ये एव मम निवासस्थानम्। एतदेव पायिण्ट्स् होटेल्। तत्र पायिण्ट्स् होटेल् मध्ये निवासं कृत्वा अहम् इदानीं गच्छन् अस्मि। वेनिस् तु बहु सुन्दरस्थानमेव। तत्र लगून्स् इति अस्ति। लगून्स् इत्युक्ते वाटर्वेस्। तत्र वाटर्वेस् समीपे जनाः गृहं निर्माणं कृत्वा निवसन्ति। बहु सुन्दरस्थानमेव वेनिस् इति। किन्तु अत्र तु ग्रामप्रदेशमेव, सर्वत्र ग्रामान्तरीक्षमेव अत्र। अधिकाः जनाः न सन्ति अत्र इटली मध्ये। केवलम् अस्माकं भारतदेशे एव कुत्रापि वयं पश्यामः सर्वत्र जनाः एव। अत्र तु न्यूनमेव जननिवासम्। एतदेव पायिण्ट् होटेल्, यत्र मम निवासस्थानमस्ति। इदानीमहं सायङ्कालस्य किञ्चित् अटनाय आगतवान्, अतः एतत् सर्वं कुर्वन् अस्मि। श्वः परश्वः किञ्चित् अधिकमेव व्यस्तः भविष्यामि इति चिन्तयित्वा अहम् अद्य एव किञ्चित् चलनचित्रीकरणं कुर्वन् अस्मि। इदानीं सायङ्कालस्य 6:30 अभवत्। इत्युक्ते भारतदेशे 3:30 होरा अधिकं भवति। इत्युक्ते भारतदेशे 10 रात्रौ अभवत्। तदेव पायिण्ट्स् होटेल् इति तेषां रिसेप्षन् स्थानं सर्वं बहु सुन्दरं, सम्यक्। इदानीं शीतलकालावस्था एव। अत्र तु अधिकतापः अस्ति, 27 अंकः सेल्सियस्।
न्यूनं तु 15 इति सेल्सियस्। अत्र जनानां न्यूनता एव, अन्यत् सर्वम् अत्र अस्ति एव, किन्तु जनाः न सन्ति। अत्र आपणानि सन्ति। अत्र खादनस्य कृते भोजनार्थम् अत्र बर्गर् किङ्ग् इति सर्वम् अत्र सन्ति एव। अस्माकं भारतदेशे पश्यतु, कुत्रापि वयं गच्छामः चेत् सर्वत्र खादनस्य कृते, भोजनस्य कृते तु बहु भिन्नप्रकारेण भोजनालयाः सन्ति एव। अत्र तु सर्वे जनाः अत्र पिज़्ज़ा इति तेषां मुख्यभोजनमेव। अत्र आपणमस्ति, अत्र अहम् इदानीं गच्छन् अस्मि। अन्यत् सर्वम् एतदेव, अधिकं नास्ति किमपि अत्र दर्शयितुं। प्रसादः पाडुवा इति नगरात् दूरे टोवो डि साको इति ग्रामे अस्मि अहम्। अत्र इटली मध्ये। इतः अहं पूर्वमेव उक्तवान्, टोनियाना इति स्थाने मम कार्यालयस्य तत्र वदामि उद्योगशाला, व्यवसायशाला, फेक्ट्री इति अहं वक्तुं शक्नोमि, तत्र अस्ति एव। अत्र कार्यालयस्य कार्यार्थमेव अत्र अहम् आगतवान् अस्मि। धन्यवादः।